नित्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महाराज। लक्ष्मीनारायणाभ्यां नमः, वामेश्वराभ्यां नमः, वाणीर्निरताभ्यां नमः, शुचिवृन्द्राभ्यां नमः, रुद्रविष्णाभ्यां नमः, द्रवेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो श्रीमः गणाधिपतिदेवताभ्यो नमः, महागौरीदेवताभ्यो नमः। नेत्रावल्याय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विश्वकर्मा मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, नेत्राय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, कृष्णाय नमः, वृद्धाय नमः, बृहोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, मधुराय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः, श्रीकृष्ण परब्रह्मणे नमः, प्राणानायम्या ओं भोः ओं भवः ओं सुवः ओं मनः ओं तपः सचिवरेण्यं भर्गो देवस्य धियो यो नः प्रचोदयात्। भो ज्योतिर्हं तमवोर्भो सुवं स्वाभ्यार्जञ्जां श्वेशवरे मङ्गले मुहूर्तेऽर्थपदयाय जम्बोद्रपेवर्तवर्षेरण्डे मेरोरसद्भागे श्रीरङ्गश्रीशलोत्रदेशे कृष्णारण्यां गोदावरियोर्मध्यप्रदेशे श्रीमहाकाली महादुर्गासद्भावराचार्य ब्रह्मणादि प्रावृतरार्थे श्रीश्वेतवराहकल्पे वैवस्वितमन्वन्तरे ग्लोबाले स्मृतमानवापरे चान्द्रमाणां प्रवादे समुद्राणां मध्ये श्री क्रोधिनाम संवत्सरे दक्षिणायने शत्रु आश्वीजमासेद्याः यां वादरः वादरस्थो हृवादरेषु नक्षत्रेषु योगेषु मकरणे मङ्गलः विशेषविशिष्टायामस्यां शोभितोः अस्यां बोधोदेवस्यां बोधोदेवस्यां जयत्कुटुम्बिनः जगद्रक्षालोदरणस्यां त्रिमहाकाल महादुर्गादेवतां तस्यां श्रीमहाकाल महादुर्गावताप्रीत्यर्थम् असगोत्रोद्भवस्य परिमलगोत्रोद्भवस्य चित्राणां देशस्य सह कुटुम्बानां। माता की जय। तत्रादर्वामहागणपरिश्रमण्य करिष्येत्, कलशाराधनमहं करिष्ये। ॐ महागणाधिपतये नमः। ॐ गणानां द्वागमहामेघमङ्गलेनामवस्त्रम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदानुशृण्वन् नातिविस्मितायनं। श्रीमहागणाधिपतये नमः। प्रार्थनापूर्वक नमस्कारान् समर्पयामि। कलशाराधनं करिष्येत्। कलशविष्णुकण्ठे दृश्यमाशाः मूले तिथिस्थितो ब्रह्मा मध्ये मात्रो गणाधिपः कुशोसारा सर्वे सप्तद्वीपासुन्दरा ऋग्वेदो यजुर्वेदस्यामेघोधर्मः अन्येष्टासुरे कलशान् समाश्रिताः। अत्र गायत्री सावित्री शान्ति पुष्टिग्रीव आयान्ते पूजार्थं धृतक्षेकारक गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु। ॐ भर्गो महाकाली महालक्ष्मी महासरस्वती दुर्गाम्बिका देव्यै नमः। महागौर्यै नमो नमः। मङ्गलागौरी देव्यै नमो नमः। ध्यानं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। महाकाली महालक्ष्मी महासरस्वती दुर्गाम्बिका देव्यै नमः। महामङ्गलागौरी देव्यै नमः। ध्यायामि। ध्याननमस्कारान् समर्पयामि। सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना सर्वदा। आवाहयामि। आसनं समर्पयामि। आसनस्थाने अक्षतां समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। स्नानीयं समर्पयामि। उमापोष्टानो अभवस्थान ओजोददातरः महार्णाय शिक्षते यो शुभदामरसराधेनः उषतेर। घृतस्नानं समर्पयामि। घृतस्नानानन्तरम् आचमनीयं समर्पयामि। मधुस्नानम्। ॐ मधुवादावदायुधो मधुशरन्नादः माद्रीरसंरोधैः मदनस्तमदमसि मधुगौरस्वरभ्यता मधुमान्नो वनस्पति मधुमापद्ये अलक्ष्मीर्मे सदां दामने आदित्यवर्णे प्रचोदयादो वनस्पतिस्य वृक्षोदवल्लभः तस्य परानिवसार्विन्दमायान्तरायाशवाय श्रियं वासय मे गृहे मातरं पद्ममारणे आपशुविद्धानि चिक्लीतवसमे गृहे देवीं मातरं शिवं वासय मे गृहे आरद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मवाहिनीं चन्द्रां हमें लक्ष्मीं जातवेदोमावः आरद्रां करणीं पुष्टिं सुवर्णानुमाणीं सूर्यां हणमयीं लक्ष्मीं जातवेदोमावः ताम् आवह जातवेदो लक्ष्मीं गामिनीं यस्यां हृणिं प्रभूतं गावो दास्योऽस्मान् इन्दो यं प्रधानहं यशुप्रभो भूत्वा जुहुयादाचमन्महं श्रियः पञ्चगशुञ्ज श्रीकामसुतेन्द्रदेव ईश्वरिन्द सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गो कात्यायनाय विद्महे कन्याकुमारी। तन्नो दुर्गी प्रचोदयात्। नमस्ते महामाय श्रीपीठे सुरवीर्दे शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गुणारूढे डोलावरभयङ्करि सर्वज्ञोदरवरदे सर्वदुष्टभयङ्गीते रजं सदा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु या देवी सर्वरूपेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुदासी नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मृत्युरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै। अष्टमा चादिभैरवी नवमासुर सिद्धेश्चेति नवदुर्गा प्रकीर्तिता। महादेवे च विद्महे विष्णुपत्ने धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके भवाम्। इदं स्तोत्रं पठित्वा मा स्तोत्रं पठेन्नरः इति सप्ततिः संज्ञा परमाप्नोति सम्पदाः। जय बोलो दुर्गा माता की जय, बोल भवानी माता की जय। काटा सर्वोपचारार्थे अभिषेकस्नानं समर्पयामि। निर्जप्रियामे गोपाय अमृतत्राजेसे जातां जनिष्यमाणां च प्रतिष्ठासु प्रतिष्ठमस्तु। प्रतिष्ठापनार्थे अक्षतां समर्पयामि। वस्त्रार्थे वस्त्रं समर्पयामि। कार्पासवस्त्रं समर्पयामि। वस्त्रं समर्पयामि। ॐ भूर्भुवः स्वः आभरणार्थे अक्षतां समर्पयामि। गन्धद्वारां धरादर्शां नित्यपुष्टाङ्गरेशीं ईश्वरीकं सर्वभूतानां तां होमवे श्रियं गन्धं समर्पयामि। भूर्भुवः स्वः मङ्गलागौर्यै नमो नमः। दुर्गाम्बिकादेव्यै नमो नमः। गन्धं समर्पयामि। हरिद्रासङ्गं सौभाग्यद्रव्याणि समर्पयामि। ॐ हरिद्रासङ्गं संयुक्तं हरिद्रासङ्गं सौभाग्यद्रव्यं समर्पयामि। कुङ्कुमं कामनात् कामसम्भवं कुङ्कुम सौभाग्यद्रव्याणि समर्पयामि। ॐ भूर्भुवः स्वः मङ्गलागौर्यै नमो नमः। दुर्गाम्बिकादेव्यै नमो नमः। कुङ्कुम सौभाग्यद्रव्याणि समर्पयामि। पुष्पैः पूजयामि। माल्यादिन गन्धेन मालत्यादिन वै प्रभो मया पुष्पाणि पूजार्थं हृदां पुष्पं समर्पयामि। ॐ नमः कुङ्कुमाष्टोत्तरशतनामार्चनं करिष्ये। ॐ दुर्गायै नमः। ॐ शिवाय नमः। महालक्ष्मी नमः। महागणां विद्यावासिन्यै नमः। तेजवत्यै नमः। महामात्रे नमः। कोटिसूर्यप्रभाय नमः। देवताय नमः। दिव्याय स्वाहा, दिव्याय स्वाहा, कृष्णाय स्वाहा, पंचमाय स्वाहा। ॐ पुनर्नैवेद्यं समर्पयामि। ॐ प्रथमाय स्वाहा, द्वितीयाय स्वाहा, तृतीयाय स्वाहा। ॐ अघोरेभ्यो भगोरेभ्यो अघोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सर्वेभ्यः। रङ्गरात्रं भवत्येनं ददाति नवद्योसानेति एकदा ब्रह्मणा भारते एकदैवमानायुस्तेजो ददाति। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती पूर्वस्था स्थापितवेदाभ्यो नमो नमः। मङ्गलमयवेदाभिवन्दनम् आत्माभिवन्दनम्। जय बोलो दुर्गा माता की जय, बोल भवानी माता की जय। नमः पार्वतीपतये हर हर महादेव हर। ॐ यज्ञेन यज्ञमोन्न देवास्तावरणानि प्रथमान्यासन् तेनाकं महिमानभुवन्न तपूर्वे साध्यासन्ति देवाः। ॐ राजाधिराजाय प्रयसायने नमो वयं वै श्रवणाय कुर्महे सुमेकामान् कामकामाय वह्यं कामेश्वरो वै श्रवणो ददातु क्रोधाय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टं राज्यं महाराज्यमाधिपत्यनयं समन्वपर्यायुषा सारोत्सारवायुषान् दादापरार्धात् पृथिवी समुदर्यन्धाय एकराजिति तपेषु श्लोको भगीतो मृतपरमेष्ठार मृतस्य सङ्ग्रहे आदिशस्य कामभूर्विश्वे देवा सदासेति वेदां ब्रह्म वेदावृतेनामुदाम्बरे तस्मै ब्रह्म च ब्रह्म च आयुकीर्तिं प्रजां ददो। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। महादेवी च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात्। वेदोत्तमनिष्ठां निर्मयामि परपूजां करिष्येत्। चित्रमाच्छादयामि चामरं दिव्यामि नृत्यं दर्शयामि नाट्यं दर्शयामि आन्दोलितमायामि प्रजामालयामि सभक्तोपचार राजोपचार देवोपचार पूजां समर्पयामि। समित्याश्रामोत्तर पूजाक्रियासु एनं सम्पूर्णां यान्ति सद्यवन्देतमच्युतं मन्त्रहीनं च परम मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर परमेश्वरि यत्पूजितं मया देव परिपूर्णं तदस्तु मे। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽहम् इति मां मत्वा क्षमस्व परमेश्वर परमेश्वरि। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। जय बोलो वेदम्बा माता की, मंगलागौरी माता की। अनेन पूर्वेण भगवान् षष्ठमदेशे प्रातःकाल पूर्वेण भगवान् श्रीमङ्गलागौरीता दुर्गाम्बिकादेवता दिव्यचरणारविन्दार्पणमस्तु। तत् ब्रह्मार्पणमस्तु, तत् विष्णार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण।